థ్యాంక్ యూ. స్క్రోల్ చేసినప్పుడు కొంచెం చిన్న పెద్ద అవుతుంది, బట్ Yes, yes, that's okay, Andy. I can pinch it out and zoom it out, zoom in. Okay. That's okay. Yeah, it's good. It's good. Thank you, Andy. हरि ओम. ध्येयं सदा परिभवघ्नमभीष्टदोहम् तीर्थास्पदं शिवविरिञ्चिनुतं शरण्यम् भृत्यार्तिहं प्रणतपालभवाब्धिपोतम् वन्दे महापुरुषते चरणारविन्दम् वंशी विभूषितकरान्नवनीरदाभात् पीताम्बरादरुणबिम्बफलाधरोष्ठात् पूर्णेन्दुसुन्दरमुखात् अरविन्दनेत्रात् कृष्णात् परं किमपि तत्त्वमहं न जाने. अहो भाग्यं नन्दगोपौ रजौकशाम् यन्मित्रं परमानन्दं पूर्णं ब्रह्म सनातनम्. वन्दे नन्दव्रजस्त्रीणां पादरेणुम् अभीक्ष्णशः यासां हरिकथोद्गीतं पुनाति भुवनत्रयम्. नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्. श्रूयतां देवदेवेश नारायण जगत्पते त्वदीयेनावधानेन कथयिष्ये शुभाः कथाः. अनंत कल्याण गुणगण महोदधिः अकारण करुणावरुणालयः सर्वतंत्र स्वतंत्रः कर्तुम् अकर्तुम् अन्यथा कर्तुम् समर्थः सर्वज्ञः सर्वेश्वरः सर्वान्तर्यामी सर्वभूतप्रियः भक्तजनोद्धारकः भक्तहृदयमकरन्द रसभ्रमरः परमात्मा श्री कृष्णः तस्य च अगणित गुणगण संपत् सद्भक्ताः भवन्तः सर्वे च. सर्वान् प्रणम्य श्रीमद्भागवत महापुराणस्य अवशिष्टांशस्य इत्युक्तौ निरोधः मुक्तिः इमे द्वे लक्षणे अवशिष्टे. तत्र निरोधलक्षणम् एकादशस्कन्धे मुक्तिलक्षणं द्वादशस्कन्धे आश्रयभूतस्य श्रीकृष्णस्य लीलामृतं दशमस्कन्ध लीलाभिः वयं ज्ञातवन्तः गीतवन्तः श्रुतवन्तः आस्वादितवन्तश्च. इदानीं पुराणदशलक्षणेषु निरोधः संयमः. निरोधशब्दः अस्माकं सुपरिचितः भवति योगसूत्रेषु. अथ योगानुशासनम् इति प्रारभ्य को नाम योगः चित्तवृत्तिनिरोधः योगः इति महर्षिः पतञ्जलिः. यत्र इन्द्रियाणां संयमनं मुख्यतया चिन्त्यते तत्र च
अत्र भागवते एकादशस्कन्धे के विशेषाः इत्युक्तौ नव योगीश्वराः ये सम्राट् भरतस्य पुत्राः सहोदराः ऋषभस्य पुत्राः कविः हरिः अन्तरिक्षः प्रबुद्धः पिप्पलायनः आविर्होत्रः द्रुमिलः चमसः करभाजनः ते नव जनकमहाराजं बोधयन्ति जनकस्य नवप्रश्नानां समाधानानि ते नवयोगेश्वराः कथयन्ति यत्र अत्यन्तम् उत्तमाः धर्माः भक्तिलक्षणानि प्रतिपादितानि यतः प्रसिद्धा उक्तिः सर्वस्यापि विश्वस्य आधारभूता प्रार्थनावसरे तन्नाम कायेन वाचा मनसेन्द्रियैर्वा कस्मिन्नपि देशे कस्मिन्नपि समाजे भगवत् प्रार्थना संदर्भे अस्मिन् श्लोके यः भावः सः भावः एव सर्वत्र दृश्यते न अन्यः एवं अयं द्वितीयाभिनिवेशतः स्यात् तेन अद्वितीयं ब्रह्म अद्वैततत्त्वमपि एकादशस्कन्धे निरूपितं भवति सर्वं ब्रह्ममयम् एषः भागः अपि अत्रैव निरूपयन्ति योगीश्वराः अत एव शृण्वन् सुभद्राणि रथाङ्गपाणेः नामानि कृष्णस्य इत्यादि उपक्रम्य गायन् विलज्जो विचरेदसङ्गः उत्तमः भक्तः भगवन्नाम गायनं कुर्वन् विचरेत् असङ्गः सन् विचरेत् गृहे कुटुंबे समाजे ह्री श्री कीर्ति इत्यादि विषये ये संगाः सन्ति तान् सर्वान् संगान् त्यक्त्वा यथा आचार्याः वदन्ति सत्संगत्वे निस्संगत्वं निस्संगत्वे निस्संगत्वम् अत्र प्रतिपादितं यस्य अनुवादः आचार्याः कुर्वन्ति ध्यायन् विलज्जो विचरेत् असंगः असंगः सन् विलज्जः सन् भगवन्नामानि गायन् विचरेत् तदेव उत्तमं जीवनमिति तर्हि भगवन्नाम संकीर्तनावसरे तत्रापि विशेष्य कलिकालेऽस्मिन् ध्येयः सः कीदृशः यस्य ध्यानं कुर्वन्तः वयं श्रवणं कीर्तनं स्मरणं पादसेवनम् अर्चनं वन्दनं दास्यं सख्यम् अन्ततः आत्मनिवेदनम् एतत् सर्वं कर्तुं प्रवर्तामहे तस्य ध्येयस्य स्वरूपं प्रतिपादयति योगीश्वरेषु अन्तिमः करभाजनः श्लोकद्वयाभ्यां तत्र प्रथमश्लोकः ध्येयं सदा परिभवघ्नम् अभीष्टदोहं तीर्थास्पदं शिवविरिञ्चिनुतं शरण्यं भृत्यार्तिहं प्रणतपाल इति संबोधनं हे प्रणतपाल भवाब्धिपोतं वंदे महापुरुषते चरणारविंदम तत्र प्रथमं विशेषणं परिभवघ्नं
कीदृशं महापुरुषं वयं वन्दामहे तर्हि यः परिभवघ्नः अस्ति। परिभवो नाम संसारः, यत्र पुनः पुनः चक्रवत् भूतानि भ्रमन्ति, तस्य नाशकः परिभवघ्नः। द्वितीयं विशेषणं वदन्ति अभीष्टदोहम्। जीवमात्रस्य अभीष्टं परमानन्दः, संपूर्ण दुःख निवृत्तिः। अन्याः सर्वाः कामनाः एतयोः द्वयोः अंशयोः मध्ये एव समाविष्टाः भवन्ति। तृतीयम् अभीष्टं किमपि न भवितुमर्हति। तीर्थास्पदम्, तीर्थानाम् अपि यः तीर्थत्वं सम्पादयति, तीर्थीकुर्वन्ति तीर्थानि भगवन्नामानि इति महात्मनः वदन्ति, महात्मानः वदन्ति। शिवविरिञ्चिनुतं शरण्यं, भगवच्चरणौ शरण्यम् इत्यत्र नास्ति केषामपि सन्देहलेशः। अद्वैतिनः, द्वैतिनः, विशिष्टाद्वैतिनः, शाक्ताः, शैवाः, वैष्णवाः, गाणपत्याः सर्वे अपि अस्मिन् अंशे एकीभवन्ति। शरण्यः केवलं परमात्मा एकः एव, ईड्यः केवलं परमात्मा एकः एव। यः ईड्यः सः एव शरण्यः। ईड्यः इत्युक्तौ स्तुत्यः, इडस्तुतौ। अतएव वेदस्य आरम्भः ईडे, भगवन्तम् ईडे, अग्निम् ईडे। वंदे महापुरुषते चरणारविंदम। एवं नवमहायोगिभिः ये धर्माः निरूपिताः तान् सर्वान् श्रुत्वा अत्यन्तं तृप्तः जनकः आत्मानं धन्यं मन्यते। पुनः अग्रे एतावत्पर्यन्तम् अस्माभिः ह्यस्तन दशकेषु पठितं गीतं श्रुतम्। अन्येपि अंशाः आसन्। अद्य पुनः उद्धव कृष्ण संवादः। यदा सप्तर्षीणां शापवशात् यदुकुलस्य संहारः अनिवार्यः, इतः परम् अधिकसमयं यावत् मत्सखा मत्सर्वस्वः एषः मूर्तिमान् परमात्मा भूतलं नालङ्करोति, भूतलं त्यक्त्वा पुनः स्वस्थानं वैकुण्ठं गमिष्यति इति ज्ञात्वा मनसि अत्यन्तं खिन्नः, विषण्णः, दुःखितः, मुग्धः उद्धवः भगवच्छरणं गच्छति। तदानीं अरे मित्र, त्वं बृहस्पति शिष्यः, महाज्ञानी, महामंत्री, एवं कथं मुग्धो भवसि? भवन्तं विहाय अहम् अत्र न तिष्ठामि, मामपि नयतु भवतास्।
त्वया अत्रैव स्थातव्यं मया सह आगन्तुम् अवकाशः नास्ति बहूनि कार्याणि अवशिष्टानि यानि मया कर्तव्यानि किञ्च एतावत्पर्यन्तम् अहं कर्तुं न पारितवान् तानि कार्याणि भवदधीनानि एव अतः अवश्यं त्वया जीवितव्यम् तर्हि मम जीवनाधारः कः तदानीं श्रीकृष्णः परमदयालुः स्वं तेजः सर्वमपि उपसंहृत्य श्रीमद्भागवते निधाय श्रीमद्भागवतम् उद्धवाय प्रयच्छति अहं सर्वदा त्वया सह एव वसामि तव हृदये एव वसामि यद्यपि भगवच्छरीरं यथा अस्मच्छरीरं सप्तधातुभिः निर्मितं भवति केवलम् उपरि चर्म सुंदरं भवति अन्तः अस्थिस्तंभं स्नायुबद्धं मांसशोणितकर्दमं चर्मावनद्धं दुर्गन्धं पात्रं मूत्रपुरीषयोः इदं शरीरम् उपनिषदः यस्य वर्णनं हिरण्मयेन पात्रेण सत्यस्यापि हितं मुखं सत्यस्य मुखम् अपिहितम् अस्ति हिरण्मयेन पात्रेण हिरण्मयं पात्रं नाम चर्म यथा शरीरे तथा सर्वत्र सर्वत्रापि सत्यं निहितं भवति गुहायाम् अत्यन्तं सूक्ष्मम् उपरि आवरणं मोहकं सुन्दरम् आकर्षकं भवति सर्वोपि संसारः उपरि दृश्यमान रूपसौन्दर्येण मोहितः सन् संसारे पतति भ्रमति पुनः पुनः निमज्जति पुनः पुनः भ्रमति पुनः पुनः दुःखानि एव अनुभवति अतः तन्न भवेत् तर्हि अवश्यमेव भगवदाश्रयः अनिवार्यः किंच भगवच्छरीरं यथा अस्माकं शरीरं तथा नास्ति अघासुर प्रसंगे यत्र चतुर्मुखः सृष्टिकर्ता प्रजापतिः ब्रह्मा भगवल्लीलाः अनुभूय सर्वान् गोपान् गोपिकाः गावः वृन्दावनं यमुनापुलीनानि सर्वं सम्यक् अवलोक्य अत्यन्तम् उदार मनसा साभिमानं वदति अहो भाग्यम् अहो भाग्यम् देवताः भाग्यशीलाः शास्त्राणि वदन्ति महाभाग्यात् देवतायाः इति मनुष्याणाम् अपेक्षया देवत्वं वरं श्रेष्ठं किमर्थं तेषां महाभाग्यमस्ति अस्माकं तु शरीरमलनिवारणाय प्रतिनित्यं स्नानादिकं कर्तव्यं भवति श्लेष्मादि शरीरमलाः प्रतिनित्यं स्रवन्ते प्रतिनित्यं शरीरं श्रान्तं भवति क्षुधया तृष्णया पीडितं भवति देवता शरीरे तत् किमपि न भवति चिन्तयन्तु रोगाः न भवन्ति जरा न भवति एकस्मिन् समये
अनेकानि शरीराणि धृत्वा सर्वत्र सञ्चरितुं प्रभवन्ति। तत् किमपि मनुष्याणां नास्ति, तन्महाभाग्यम्। यथा स्वर्गदेवतानां भाग्यं तदपेक्षया सत्यलोकस्य, महर्लोकस्य, जनोलोकस्य, तपोलोकस्य भाग्यमधिकम्। ये वैकुंठे वसन्ति, ये कैलासे वसन्ति, तेषां भाग्यमधिकम्। किञ्च अत्र ब्रह्मा वदति तेषां सर्वेषां भाग्यवताम् अपेक्षया अधिकं भाग्यं वृन्दावनस्थानाम्। अत एव द्विरुक्तिः, अहोभाग्यम् अहोभाग्यम्। हेतुः कः एतेषाम् अहोभाग्यत्वे? यत् अन्यत्र तु सः परमात्मा सर्वेषाम् आश्रयणीयः स्वामी, नियन्त्रकः, ईश्वरः भवति। किञ्च अत्र वृन्दावने ये वसन्ति तेषां सर्वेषाम् एषः परमात्मा वैकुण्ठाधीश्वरः त्रैलोक्यमोहनः मित्रं भवति। अनेन सह ते यथेच्छं क्रीडन्ति। तैः सह एषः स्नाति, मज्जति, क्रीडति, पलायते, चलति, नृत्यति, गायति, हसति, रोदिति, सर्वं करोति एतैः सह। नारायण नारायण नारायण। तस्यां स्तुतौ अन्ते आदौ एव ब्रह्मा वदति श्रीकृष्णस्य यत् शरीरं वयं सः देवकी नन्दनः इति कृत्वा वयं सर्वे अपि कस्याश्चित् मातुः उदरात् एव उत्पन्नाः। अस्माकं शरीराणि सप्तधातुमयानि, अस्मन् मातुः शरीरमपि सप्तधातुमयमेव। तथैव कृष्णस्य इति चिन्तनं सहजम्। किञ्च तद्विषये ब्रह्मा वदति तद् असत्यम्। अत्र वृन्दावने यः गोपसखा कृष्णः तस्य शरीरं किम् इत्युक्तौ सत्यज्ञानानन्दानन्दरसमात्रैकमूर्तयः। सत्यं ज्ञानमनन्तं ब्रह्म इति यद् उपनिषद्वचनमस्ति, सत्यं ज्ञानम् आनन्दः। चिन्मात्रं तादृशस्य चिन्मात्रस्य यः रसः, सः रसः एव मूर्तिमान् भवति श्रीकृष्णः। यथा भागवत विषये आरंभे शुकः वदति अथवा व्यासः वदति इति, निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रव संयुतं पिबत भागवतं रसं। रसस्वरूपं भागवतं। यथा भगवत्याः दिव्यश्री मंगल विग्रह विषये महर्षिः मार्कण्डेयः वदति अतीव तेजसः कूटं ज्वलन्तमिव पर्वतं ददृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम् अतुलं तत्र तत्तेजः सर्वदेव शरीरजम् एकस्थं तदभूत्। तत् एकस्थम अभूत्। सर्वदेव शरीरजं यत् अत्यन्तं श्रेष्ठं तेजः, तेजोमयमेव शरीरं भगवत्याः शरीरम् इत्युक्तौ यथा अस्मत् शरीरं तथा नास्ति।
तेजः एव शरीरम्। तथा अत्र भागवते वदन्ति श्रीकृष्णस्य शरीरम् इत्युक्तौ सच्चिदानन्दपरब्रह्मणः रसमूर्तस्य रसभूतस्य, यतो हि उपनिषदः भगवतः एकं नाम वदन्ति रसो वै सः। सः कः इत्युक्तौ रसः। अतः अग्रे वदन्ति रसगृह्येवायं लब्ध्वा आनन्दी भवति। तैत्तिरीयवाक्यम्। यः रसं प्राप्नोति सः आनन्दी भवति। सः रसः एव मूर्तिमान् श्रीकृष्णः। तादृशं दिव्य शरीरं त्यजति। तादृशेन दिव्य शरीरेण श्रीकृष्णः गोकुले, वृंदावने, मथुरायां, द्वारकायां, कुरुक्षेत्रे सर्वत्र संचरति। सर्वं विश्वं पुनाति, सर्वान् अनुगृह्णाति। तादृशः इदानीं शरीरं त्यक्त्वा गच्छतीति सोढुं न सहते उद्धवः। तदानीं सः अनुगृह्णीय वदति एवं चिंता मा करोतु, चिंता मा करोतु, त्यजतु चिंता। भवान् शास्त्रज्ञः, भवान् तत्त्वज्ञः, भवान् मम सखा, मम बहिर्गतः प्राणः। भवानेव एवं वदति चेत् कथम्? अतः भगवान् स्वकीयं सर्वं तेजः सर्वं रसं श्रीमद्भागवते निधाय यदा गन्तुम् उपक्रमते तदा पुनः उद्धवः चरणौ उपसंगृह्य नमस्कृत्य नेत्राश्रुजलैः भगवच्चरणारविन्दौ अभिषिच्य मुहुर्मुहुः अष्टरोमाञ्चैः अत्यन्तम् उद्विग्नः सः बहून् प्रश्नान् करोति। तस्य उद्धवस्य प्रश्नसमाधानार्थं ये उपदेशाः भगवता सम्पादिताः सः एव श्रीमद्भागवत महापुराणस्य 11 स्कन्धस्य विषयः। तस्य आरम्भः भवति आदौ गुरुतत्त्वं बोधयति। 40 गुरवः, 24 संख्याकाः गुरवः। गुरुत्वदृष्टिः अस्माकं भवेत्, न तु गुरौ। तदनन्तरं कदाचित् ब्रह्मणे परमात्मा हंसरूपेण अवतीर्य क्रियायोगं बोधयति। हंसावतारः, हंसोपदेशाः ते एवञ्च बहूनां प्रश्नानां समाधानं वदति। श्रीमद्भागवते 11 स्कन्धे अनेके उत्तमोत्तमाः विशेषाः ये शास्त्रेषु अन्यत्र कुत्रापि न लभ्यन्ते। यद्यपि भगवद्गीतायाः व्याख्यानं भाष्यमेव श्रीमद्भागवतम् इति महात्मानः वदन्ति, तथापि गीतायां त्रैगुण्यं प्रतिपादितमस्ति। निस्त्रैगुण्यो भव इति अर्जुनं प्रति भगवान् उपदिशति च। निस्त्रैगुण्यो भव, गुणातीतो भव।
किंच नैर्गुण्यं नाम किं गुणातीतत्वं नाम किं यद्यपि गुणात्रय विभाग योगे 14 अध्याये अनेके विशेषाः सूचिताः तत्त्वच ऊर्ध्वं गच्छन्ति सत्त्वस्थाः मध्ये तिष्ठन्ति राजसाः एवं सात्विकानां राजसानां तामसानां कीदृशं भवति जीवनं तत्सर्वं प्रतिपादितम् अत्र एकादशस्कन्धे ते त्रयः यथा तत्र प्रतिपादिताः अत्र ततः अग्रे गुणातीताः अथवा निर्गुणाः कथं भवन्ति नैर्गुण्यम् अत्र प्रतिपादितम् तत् दान विषये यज्ञ विषये तपो विषये अर्चनादि विषये ते सर्वेपि विषयाः अत्र विशिष्टाः ईषणा शब्दः उपनिषत्सु शास्त्रेषु प्रसिद्धः ईषणाः नाम कामनाः ईषणात्रयरहित अंतःकरणेन इत्यादि बहुत्र वयं पठामः शृणुमः तत्र पुत्रेषणा लोकेषणा वित्तेषणा इति सामान्यतः ईषणात्रयं वदन्ति विशेष्य अत्र एकादशे स्कन्धे वित्तेषणा त्यागः कथं कर्तव्यः वित्तेषणा स्वरूपं किं तस्य परिणामाः के तत्सोदाहरणम् अवंती देशे उज्जयिनी क्षेत्रे कश्चित् आसीत् धनिकः तस्य जीवनोदाहरणेन भगवान् उद्धवं बोधयति पुनश्च क्रियायोगं बोधयति अग्रे कथं मम उपासनं कर्तव्यं कथं पूजनादिकं कर्तव्यं मूर्तयः कतिविधाः विधानानि कतिविधानि पूजास्थानानि कतिविधानि उपकरणानि कानि उपायाः के मंत्राः के होमः कथम् अंगानि कानि आवरणदेवताः परिवारदेवताः काः कथं भगवत्सेवनं कर्तव्यं तत्रैव अन्ते यद्वयम् आगमाः आगमाः इति वदामः विशेष्य मन्दिरादिविषयेषु तस्यापि अत्यन्तम् उत्तमं बोधनम् अत्र करोति भगवान् उद्धवं प्रति एवं ज्ञानयोगः क्रियायोगः ध्यानयोगः अष्टांगयोगः चतुर्णां वर्णानां चतुर्णाम् आश्रमाणां धर्माः एवं बहुविध ज्ञान विषयाः अस्मिन् एकादशे स्कन्धे निरूपिताः तेषां सर्वेषां तत्त्वानां यः उपदेशः तस्य महाभागवतः नारायणः गुरुवायूरक्षेत्रे स्वरोगनिवारणाय श्रीकृष्णं स्तुवन् भागवतसारं यद्दशकैः गायति तत्र 93 दशक प्रभृति अवशिष्टानि 8 दशकानि शक्यन्ते चेत् वयम् अद्य पठामः अथवा किञ्चित् अवशिष्टं श्वः अपि पठितुं शक्यते द्वादशे स्कन्धे
बुद्धावतारः, कलेः अवतारः, कलिधर्माः, जन्मेजयात् परं सोमवंशे के राजानः, भूभृताम् अन्ये के वंशाः तान् सर्वान् वर्णयति। तदनन्तरं परीक्षितः मोक्षः, देहत्यागः, वेदवृक्षस्य विस्तारः, मार्कण्डेयाय मायादर्शनं, द्वादशादित्यानां याः गतयः ये धर्माः, ये विशेषाः, तान् सर्वान्, तथैव भगवतः यः व्यूहः उपासनाकाण्डे चतुर्व्यूहं कृष्णं भजन्ते भक्ताः, तत्र प्रद्युम्नः, अनिरुद्धः, संकर्षणः, एते त्रयः, मुख्यः श्रीकृष्णः। एवं यः व्यूहः तस्य सूक्ष्मं तत्त्वम् एतत् सर्वं द्वादशे स्कन्धे, अन्ते पुनः समग्रस्य द्वादशस्कन्धात्मकस्य श्रीमद्भागवतपुराण विषयस्य सारांशाः, नाम किं किम् एतावत्पर्यन्तं विहङ्गमावलोकन रूपं प्रतिपाद्य अन्ते भागवत महिमानं गायन् शुकः उपरमते श्रीमद्भागवतात्। अन्ते नाम संकीर्तनं यस्य सर्वपापप्रणाशनं प्रणामो दुःखशमनः तन्नमामि हरिं परम् इति वचनेन भागवतं पूर्णतामेति। तादृशस्य द्वादशस्कन्धस्य च यः विशेषः नारायणेन परिगीतः तदेव वयमपि मनसा गुरुवायूरक्षेत्रं गत्वा भगवत्पुरतः स्थित्वा शान्तेन मनसा एकाग्रचित्तेन श्रद्धया तत्सर्वं गायामः, पठामः, तस्य रसास्वादनं कुर्मः। आगच्छन्तु, आरभामहे। बन्धुस्नेहं विजह्यां तव हि करुणया त्वय्युपावेशितात्मा, बन्धुस्नेहं विजह्यां तव हि करुणया पावेशितात्मा। बन्धुस्नेहं विजह्यां तव हि करुणया त्वय्युपावेशितात्मा। सर्वं त्यक्त्वा चरेयं सकलमपि जगद्वीक्ष्य मायाविलासम्, सर्वं त्यक्त्या चरेयं सकलमपि जगद्वीक्ष्य मायाविलासम्। सर्वं त्यक्त्वा चरेयं सकलमपि जगद्वीक्ष्य मायाविलासम्। नानान्त्वाद्भ्रान्तिजन्यात् सति खलु गुणदोषावबोधे विधिर्वा, नानात्वात् भ्रान्तिजन्यात् सति खलु गुणदोषावबोधे विधिर्वा। नानात्वात् भ्रान्तिजन्यात् सति खलु गुणदोषावबोधे विधिर्वा। व्यासेधो वा कथन्तौ द्वयि निहितमतेः वीतवैषम्यबुद्धेः। अत्र आगच्छतु मनोहरजी, आइए जी। व्यासेधो वा कथन्तौ त्वयि निहितमतेर्वीतवैषम्यबुद्धेः। व्यासेधो वा कथन्तौ त्वयि निहितमतेर्वीतवैषम्यबुद्धेः। उत्तमम्। क्षुतृष्णालोपमात्रे
सततकृतधियो जन्तवः सन्त्यनन्ताः कृष्णालोपमात्रे सततकृतधियो जन्तवः सन्त्यनन्ताः क्षुतृष्णालोपमात्रे सततकृतधियो जन्तवः सन्त्यनन्ताः तेभ्यो विज्ञानवत्वात् पुरुष इह वरस्तज्जनिर्दुर्लभैव तेभ्यो विज्ञानवत्वात् पुरुष इह वरस्तज्जनिर्दुर्लभैव तेभ्यो विज्ञानवत्वात् पुरुष इह वरस्तज्जनिर्दुर्लभैव ఐ థింక్ గురూజీ మీ మీట్లో ఉంది. ఆప్యాత్మాత్మనస్య సుహృదపి చ రిపుర్యస్త్వయి तापोच्छित्तेरुपायं स्मरति स हि सुहृत् स्वात्मवैरी ततोऽन्यः ఆపోచ్ఛిత్తేరుపాయం స్మరతి సహి సుహృత్ స్వాత్మవైరీ తతోన్యః ఆపోచ్ఛిత్తేరుపాయం స్మరతి సహి సుహృత్ స్వాత్మవైరీ తతోన్యః त्वत्कारुण्ये प्रवृत्ते क इव न हि गुरुर्लोकवृत्तेऽपि भूमन् त्वत्कारुण्ये प्रवृत्ते स इव नहि गुरुर्लोकवृत्ते भूमन् त्वत्कारुण्ये प्रवृत्ते स इव नहि गुरुर्लोकवृत्ते भूमन् सर्वाक्रान्तापि भूमिर्न हि चलति ततः सत्क्षमां शिक्षयेयम् सर्वाक्रान्तापि भूमेः अविचलति ततः सत्क्षमां शिक्षयेयम् ततः सत्क्षमम् सर्वाक्रान्तापि भूमिर्न न हि चलति ततः सत्क्षमां शिक्षयेयम् गृह्णीयामीश तत्तद् विषयपरिचयेऽप्यप्रसक्तिं समीरात् गृह्णीयामीश तत्तद्विषयपरिचयेऽप्यप्रसक्तिं समीरात् गृह्णीयामीश तत्तद्विषयपरिचयेऽप्यप्रसक्तिं समीरात् व्याप्तत्वं चात्मनो मे गगनगुरुवशात् भातु निर्लेपता च व्याप्तत्वं चात्मनो मे व्याप्तत्वं चात्मनो मे गगनगुरुवशात् भातु निर्लेपता च उत्तमम् स्वच्छस्यां पावनोऽहं मधुर उदकवद् वह्निवन्मास्म गृह्णाम् स्वच्छस्यां पावनोऽहं उदकवद्वह्निवन्मास्म गृह्णाम् स्वच्छस्यां पावनोऽहं मधुर उदकवद् वह्निवन्मास्म गृह्णाम् सर्वान्नीनोऽपि दोषं तरुषु तमिव मां सर्वभूतेष्ववेयाम् सर्वाङ्गीनोऽपि दोषं तरुषुतमिव मां सर्वभूतेष्ववेयाम् सर्वाङ्गीनोऽपि दोषं तरुषुतमिव मां सर्वभूतेष्ववेयाम् पुष्टिर्नष्टिः कलानां शशिन इव तनोर्नात्मनोऽस्तीति विद्याम् पुष्टिर्नष्टिः कलानां शशिन इव तनोर्नात्मनोऽस्तीति विद्याम् पुष्टिर्नष्टिः कलानां शशिन इव तनोर्नात्मनोऽस्तीति विद्याम् ओ या दिव्यस्तमार्तण्डवदपि च तनुष्वेकतां त्वत्प्रसादात्
तोया दिव्यस्तमार्ताण्डवदपि च तनुष्वेकता त्वत्प्रसादात्। उत्तमम्। स्नेहाद्व्याधास्तपुत्र प्रणयमृतकपोतायितो मास्म भुवम्। स्नेहाद्यानात्पुत्र प्रणयमृतकपोदायितो मामभूवम्। स्नेहाद्याधात्पुत्र प्रणयमृतकपोदायितो मास्मभूवम्। प्राप्तं प्राश्नन् सहेयक्षुधमपि शयुवत् सिन्धुवत्स्यामगाधः। प्राप्तं पार्श्वं सहेय शुभमपि शयुवत् सिन्धुवत्स्यामगाधः। प्राप्तं प्राश्नं सहेय शुभमपि शयुवत् सिन्धुवत्स्यामगाधः। मापप्तं योषिदादौ शिखिनिशलभवद् भृङ्गवत्सारभागी। मापप्तं योषिदादौ शिखिनिशलभवद् भृङ्गवत्सारभागी। मापप्तं योषिदादौ शिखिनिशलभवद् भृङ्गवत्सारभागी। भूयासं किन्तु तद्वद् धनचयनवशान् माहमीश प्रणेशम्। भूयासं किन्तु धनचयनवशान् माहमीश प्रणेशम्। भूयासं किन्तु तद्वत् धनचयनवशान् माहमीश प्रणेशम्। उत्तमम्। मा बध्यासं तरुण्या गज इव वशया नार्जयेयं धनौघम्। माधत्स्यासं तरुण्या गज इव वशया नार्जयेयं धनौघम्। मावध्यासं तरुण्या गज इव वशया नार्जयेयं धनौघम्। हरतान्यस्तं हि माध्वी हर इव मृगवन्मामुहं ग्राम्यगीतैः। हरतान्यस्तं हि माध्वी हर इव मृगवन्मामुहं ग्राम्यगीतैः। हरतान्यस्तं हि माध्वी हर इव मृगवन्मामुहं ग्राम्यगीतैः। नात्या सज्जेय भोज्ये झष इव बडिशे पिङ्गलावन्निराशः। नात्या सज्जेय भोज्ये झष इव बडिशे पिङ्गलावन्निराशः। नात्या सज्जेय भोज्ये झष इव बडिशे पिङ्गलावन्निराशः। सुप्यां भर्तव्ययोगात् कुरर इव विभो सामिषोऽन्यैर्न हन्यै। सुप्यां भर्तव्ययोगात् कुरर इव विभो सामिषोऽन्यैर्नहन्यै। सुप्यां भर्तव्ययोगात् कुरर इव विभो सामिषोऽन्यैर्नहन्यै। उत्तेयम्। वर्तेयत्यक्तमानः सुखमतिशिशुवन्निस्सहायश्चरेयम्। वर्तेयत्यक्तमानः वर्तेयत्यक्तमानः सुखमतिशिशुवन्निस्सहायश्चरेयम्। कन्याया एकशेषो वलय इव विभो वर्जितान्योन्यघोषः। कन्याया एकशेषो वलय इव विभो वर्जितान्योन्यघोषः। कन्याया एकशेषो वलय इव विभो वर्जितान्योन्यघोषः। त्वच्चित्तो नावबुद्ध्यै परमिषु कृदिवक्ष्माभृदायानघोषम्। त्वच्चित्तो न बुद्ध्यै परमिषु दिवक्ष्माभृदायानघोषम्। त्वच्चित्तो नावबुद्ध्यै परमिषु दिवक्ष्माभृदायानघोषम्। गेहेष्वन्यप्रणीतेष्वहिरिव निवसान्युन्दुरोर्मन्दिरेषु। गेहे वन्य
नीते वरिरिव निवसान् युक्तुरोर्मन्दिरेषु येहेष्वन्यप्रणीतेषु वरिरिव निवसान् युक्तुरोर्मन्दिरेषु उत्तम त्वय्येव त्वत्कृतं त्वं क्षपयसि जगदित्यूर्णनाभात् प्रतीयाम् त्वय्येव त्वत्कृतं त्वं क्षपयसि जगदि यूढनाभातीयाम् त्वय्येव त्वत्कृतं त्वं क्षपयसि जगदि यूढनाभात् प्रतीयाम् त्वच्चिन्ता त्वत्स्वरूपं कुरुत इति दृढं शिक्षये पेशकारात् त्वच्चिन्ता त्वत्स्वरूपं परिदृढं शिक्षये त्वच्चिन्ता त्वत्स्वरूपं कुरुते दृढं शिक्षये पेशकारात् विड्भस्मात्मा च देहो भवति गुरुवरो यो विवेकं विरक्तिम् विभस्मात्मा च देहो भवति गुरुवरो यो विवेकं विरक्तिम् विभस्मात्मा च देहो भवति गुरुवरो यो विवेकं विरक्तिम् धत्ते सञ्चिन्त्यमानो मम तु बहुरुजा पीडितोऽयं विशेषात् हस्ते सञ्चिन्त्यमानो मातुबहुधा पीडितोऽयं विशेषात् हस्ते सञ्चिन्त्यमानो मातुबहुधा पीडितोऽयं विशेषात् उत्तमम् ही मे देहमोहं त्यजन पवनपुराधीश यत्प्रेम हेतोः हि मे देहमोहं त्यजपवनपुराधीशयत्प्रेमहेतोः हि मे देहमोहं त्यजपवनपुराधीशयत्प्रेमहेतोः ये हे वित्ते कलत्रादिषु च विवशितास्त्वत्पदं विस्मरन्ति ये हे वित्तकलत्रादिषु च विस्मरन्ति ये हे वित्ते कलत्रादिषु च विवशितास्त्वत्पदं विस्मरन्ति सोऽयं वह्ने शुनो वा परमिह परतः साम्प्रतं चाक्षिकर्ण सोऽयं वह्ने शृणो वा परमिह परतः साम्प्रतं चाक्षिकर्ण सोऽयं वह्ने शृणो वा परमिह परतः साम्प्रतं चाक्षिकर्ण त्वग्जिह्वाद्या विकर्षन्त्यवशमत इतः कोऽपि न त्वत्पदाब्जे त्वज्जिह्वाद्या विकर्षन्त्यवशमत इतः कोऽपि न त्वत्पदाब्जे त्वज्जिह्वाद्या विकर्षन्त्यवशमत इतः कोऽपि न त्वत्पदाब्जे उत्तमम् दुर्वारो देहमोहो यदि पुनरधुना तर्हि निःशेषरोगान् दुर्वान् देहमोहो यदि पुनरधुना तर्हि निःशेषरोगान् दुर्वारो देहमोहो यदि पुनरधुना तर्हि निःशेषरोगान् कृत्वा भक्तिं दृढिष्ठां कुरु तव पदपङ्केरुहे पङ्कजाक्ष कृत्वा भक्तिं द्रढिष्ठां कृत्वा भक्तिं द्रढिष्ठां कुरु तव पदपङ्केरुहे नूनं नानाभवान्ते समधिगतमिमं मुक्तिदं विप्रदेहम् क्षुद्रे हा हन्त मामा क्षिप विषयरसे पाहि मां मारुतेश क्षुद्रेण हाहन्तमामा शिवविषयरसे
इमां मारुतेश क्षुद्रे हान्तमामा क्षिपविषयरसे पाहिमां मारुतेश। उत्तमम्। इति पंचविंशतेर्गुरुभ्यः शिक्षणीयस्य वर्णनं 93तमं दशकं। भक्तवत्सल भगवान् की शुद्धा निष्काम धर्मैः प्रवर गुरुगिरा तत्स्वरूपं पदं परन्ते। शुद्धां विश्वां धर्मैः गुरुगिरा तत्स्वरूपं वदन्ते। शुद्धां विश्वां धर्मैः गुरुगिरा तत्स्वरूपं वदन्ते। शुद्धं देहेन्द्रियादिव्यापगतमखिलं व्याप्तमावेदयन्ते। शुद्धं देहेन्द्रियाणिव्यापगतमखिलं व्याप्तमावेदयन्ते। शुद्धं देहेन्द्रियादिव्यापगतमखिलं व्याप्तमावेदयन्ते। नानात्वस्थौल्यकार्ष्यादितु गुणजवपुः संगतोऽध्यासितन्ते। नानात्वत्स्थौल्यकार्ष्यादितु गुणजवपुः संगतोऽध्यासितन्ते। संगतोऽध्यासितन्ते। गुणजवपुः संगत वह्ने वह्नेर्दारुप्रभेदेष्विव महदणुता दीप्तता शान्ततादि। वह्नेर्दारु भेदे शिवादु दीप्तकाशि। वह्नेर्दारु भेदे शिवमहदनुता दीप्तकाशि। उत्तमम्। आचार्याख्याधरस्थारणि समनुमिलच्छिष्य रूपोत्तरारणि। शिष्यरूपोत्तरारणि। आचार्याख्याधरस्थारणि समनुमिलच्छिष्यरूपोत्तरारणि। आवेदोद्भासितेन स्फुटतर परिबोधाग्निना दह्यमाने। कर्माली वासना तत्कृततनुभुवन भ्रान्तिकान्तारपूरे। कर्माणि वासना तत्तनुभुवन भ्रान्तिकान्तारपूरे। कर्माणि वासना तत्तनुभुवन भ्रान्तिकान्तारपूरे। गाह्या भावेन विद्या शिखिनि च विरते त्वन्मयी खल्वस्था। गाह्या भावेन विद्या शिखिनि च विरते त्वन्मयी खल्वस्था। गाह्या भावेन विद्या शिखिनि च विरते त्वन्मयी खल्वस्था। उत्तमम्। एवं त्वत्प्राप्तितोऽन्यो न हि खलु निखिल क्लेशहानेरुपायः। एवं त्वत्प्राप्तितोऽन्यो न हि खलु निखिल क्लेशहानेरुपायः। एवं त्वत्प्राप्तितोऽन्यो न हि खलु निखिल क्लेशहानेरुपायः। नैकान्तात्यन्तिकास्ते कृषिवदगदषाड्गुण्यषट्कर्मयोगाः। नैकान्तात्यन्तिकास्ते विवदगदषाड्गुण्यषट्कर्मयोगाः। नैकान्तात्यन्तिकास्ते विवदगदषाड्गुण्यषट्कर्मयोगाः।
दुर्वैकल्यैरकल्या अपि निगमपथास्तत्फलान्यप्यवाप्ता दुर्वैकल्यैरकल्या अपि निगमपथास्तत्फलान्यप्यवाप्ता दुर्वैकल्यैरकल्या अपि निगमपथास्तत्फलान्यप्यवाप्ता मत्तास्त्वां विस्मरन्तः प्रसजति पतने यान्त्यनन्तान् विषादान् मत्तास्त्वं विस्मरन्तः सजति पतने यान्त्यनन्तान् विषादान् मत्तास्त्वां विस्मरन्तः सजति पतने यान्त्यनन्तान् विषादान् उत्तमम् त्वल्लोकादन्यलोकः क्वनु भयरहितो यत्परार्धद्वयान्ते त्वल्लोकानन्यलोकः यत्परार्धद्वयान्ते त्वद्भीतः सत्यलोकेऽपि न सुखवसतिः पद्मभूः पद्मनाभा त्वदभीतः सत्यलोके न प्रवसति पद्मभूः पद्मनाभः त्वदभीतः सत्यलोकेऽपि न सुखवसति पद्मभूः पद्मनाभः एवं भावे त्वधर्मार्जितबहुतमसां का कथा नारकाणाम् एवं भावे स्वधर्मार्जितबहुतमसां एवं भावे स्वधर्मार्जितबहुतमसां तन्मे त्वं छिन्धि बन्धं वरद कृपणबन्धो कृपापूरसिन्धो तन्मे त्वं छिन्धि बन्धं महापूरसिन्धो तन्मे त्वं छिन्धि बन्धं वरकृपणबन्धो महापूरसिन्धो उत्तमम् याथार्थ्यात् त्वन्मयस्यैव हि मम न विभो वस्तुतो बन्धमोक्षौ यथार्थ्यात्वन्यस्यैव मम विभो वस्तुतो बन्धमोक्षौ याथार्थ्यात्वन्मयस्यैव मम विभो वस्तुतो बन्धमोक्षौ माया विद्यातनुभ्यां तव तु विरचितौ स्वप्नबोधोपमौ तौ माया विद्यातनुभ्यां तव विरचितौ स्वप्नबोधोपमौ माया विद्यातनुभ्यां तव विरचितौ स्वप्नबोधोपमौ बद्धे जीवद्विमुक्तिं गतवति च भिदा तावती तावदेकः बद्धे जीवद्विमुक्तवति च भिदा तावती तावदेकः बद्धे जीवद्विमुक्तिं गतवति च भिदा तावती तावदेकः भुङ्क्ते देहद्रुमस्थो विषयफलरसान् नापरो निर्व्यथात्मा देहमस्थो विषयफलरसान्नापरो भुङ्क्ते देहद्रुमस्थो विषयफलरसान्नापरो निर्व्यथात्मा उत्तमम् जीवन्मुक्तत्वमेवं विधमिति वचसा किं फलं दूरदूरे जीवन्मुक्तत्वमेवं विधमिति वचसा किं फलं दूरदूरे जीवन्मुक्तत्वमेवं विधमिति वचसा किं फलं दूरदूरे तन्नामा शुद्धबुद्धेर्न च लघुमनसः शोधनं भक्तितोऽन्यतो तन्नामा शुद्धबुद्धेर्न च लघुमनसः शोधनं भक्तितोऽन्यत् तन्नामा शुद्धबुद्धेर्न च लघुमनसः शोधनं भक्तितोऽन्यत् तन्मे विष्णो कृषीष्ठास्त्वयि कृतसकलप्रार्पणं भक्तिभारम् तन्मे विष्णु श्रीष्ठा स्वरिकृतसकल
प्रार्थनं भक्तिभारम् तन्मे विष्णु श्रीष्ठा वैकुंठ सकल अर्पणं भक्तिभारम् येन स्यामंक्षु किंचित् गुरुवचनमिलत्वत्प्रबोधस्त्वदात्मा येन स्यामंशु किंचित् गुरुवचनमिलत्वत्प्रबोधस्त्वदात्मा उत्तमम् शब्द ब्रह्मण्यपीह प्रयतितमनसस्त्वान्न जानन्ति केचित् शब्द ब्रह्मण्यपीह प्रयतितमनसस्त्वान्न जानन्ति केचित् कष्टं वन्ध्यश्रमास्ते चिरतरमिह गां बिभ्रते निष्प्रसूतिम् कष्टं वन्ध्यश्रमास्ते चिरतरमिहगां बिभ्रते निष्प्रसूतिम् कष्टं वन्ध्यश्रमास्ते चिरतरमिहगां बिभ्रते निष्प्रसूतिम् यस्यां विश्वाभिरामाः सकलमलहरा दिव्यलीलावताराः यस्यां विश्वाभिरामः सकल दिव्यलीलावताराः यस्यां विश्वाभिरामः सकल दिव्यलीलावताराः सच्चित् सान्द्रं च रूपं तव न निगदितं तान्न वाचं भ्रियासम् सच्चित् सान्द्रं च रूपं तव निगदितं तान्न वाचं प्रियासम् सच्चित् सान्द्रं च रूपं तव निगदितं तान्न वाचं प्रियासम् उत्तमम् यो यावान् यादृशो वा त्वमिति किमपि नैवावगच्छामि भूमन् यो यावन्यदृशो वा त्वमिति किमपि नैवावगच्छामि भूमन् यो यावान्यदृशो वा त्वमिति किमपि नैवावगच्छामि भूमन् नैवं चानन्यभावस्त्वदनुभजनमेवाद्रिये चैद्यवैरिन् नैवं चानन्यभावस्त्वदनुभजनमेवाप्रिये चैद्यवैरिन् नैवं चानन्यभावस्त्वदनुभजनमेवाप्रिये चैद्यवैरिन् एवमेव त्वल्लिङ्गानां त्वदङ्घ्रि प्रियजनसदसां दर्शनस्पर्शनादिः त्वल्लिङ्गा प्रियतमसरुता दर्शनस्पर्शनादिः त्वल्लिङ्गानां त्वदङ्घ्रिप्रियतमसरुता दर्शनस्पर्शनादिः भूयान्मे त्वत्प्रपूजा नतिनुति गुणकर्मानुकीर्त्यादरोऽपि भूयान्मे तत्पूजा दिनुति गुणकर्मानुकीर्त्यादरोऽपि भूयान्मे तत्पूजा दिनुति गुणकर्मानुकीर्त्यादरोऽपि उत्तमम् यद्यल्लभ्येत तत्तत् तव समुपहृतं देवदासोऽस्मि तेऽहम् यद्यल्लभ्येत तव संवहृतं देवदासोऽस्मि तेऽहम् यद्यल्लभ्येत तव समुपहृतं देवदासोऽस्मि तेऽहम् त्वद्गेहोन्मार्जनाद्यं भवतु मम मुहुः कर्म निर्मायमेव त्वद्गेहोन्मार्जनाद्यं भवतु मम मुहुः कर्म निर्मायमेव त्वद्गेहोन्मार्जनाद्यं भवतु मम मुहुः कर्म निर्मायमेव सूर्याग्निब्राह्मणात्मा दिषु लसितचतुर्बाहुमाराधये त्वाम् सूर्याग्निब्राह्मणात्मा दिषु लसितचतुर्बाहुमाराधये त्वाम् सूर्याग्निब्राह्मणात्मा
आत्मादिषु लसितचतुर्मानः त्वत्प्रेमार्द्रत्वरूपो मम सततमभिष्यन्दतां भक्तियोगः भक्तियोगः प्रेमार्द्रत्वरूपो मम सततमभिष्यन्दतां भक्तियोगः उत्तमम् ऐक्यन्ते दान होमौ व्रत नियम तपः सांख्य योगैर्दुरापम् ऐक्यं होम ऐक्यं दान होम त्वत्सङ्गेनैव गोप्यः किल सुकृतितमाः प्रापुरानन्दसान्द्रम् त्वत्सङ्गेनैव गोप्यः किल सुकृतितमाः प्रापुरानन्दसान्द्रम् त्वत्सङ्गेनैव गोप्यः किल सुकृतितमाः प्रापुरानन्दसान्द्रम् भक्तेष्वन्येषु भूयस्वपि बहुमनुषे भक्तिमेव त्वमासाम् भक्तेष्वन्येषु भूयस्वपि बहुमनुषे भक्तिमेव त्वमासाम् भक्तेष्वन्येषु भूयस्वपि बहुमनुषे भक्तिमेव त्वमासाम् तन्मे त्वद्भक्तिमेव दृढय हरगदान् कृष्णवातालयेश तन्मे त्वद्भक्तिमेव दृढय हरगदान् कृष्णवातालयेश। उत्तमम् इति तत्त्वज्ञानोत्पत्ति प्रकार वर्णनम् बन्धमोक्षस्वरूपवर्णनम् अभक्तनिन्दापूर्वकं भक्तिप्रार्थनावर्णनं च चतुर्नवतितमं दशकम्। भक्तवत्सल भगवान् की जय, मोक्षदायक मुकुंद की जय। आदौ हैरण्यगर्भीं तनुमविकलजीवात्मिकामास्थितस्त्वम् भैरण्यगर्भे तनुमविकलजीवात्मिकामास्थितस्त्वम् आदौ हैरण्यगर्भे तनुमविकलजीवात्मिकामास्थितस्त्वम् जीवत्वं प्राप्य माया गुणगणखचितो वर्तसे विश्वयोने जीवत्वं प्राप्य खचितो वर्तसे विश्वयोने जीवत्वं प्राप्य माया खचितो वर्तसे विश्वयोने तत्रोद्वृद्धेन सत्त्वेन तु गुणयुगलं भक्तिभावं गतेन तत्रोद्वृद्धेन सत्त्वेन तु गुणयुगलं भक्तिभावं गतेन तत्रोद्वृद्धेन सत्त्वेन तु गुणयुगलं भक्तिभावं गतेन छित्त्वा सत्त्वं च हित्वा पुनरनुपहितो वर्तिता हे त्वमेव छित्त्वा सत्त्वं च हित्वा पुनरनुपहितो वर्तिता हे त्वमेव छित्त्वा सत्त्वं च हित्वा पुनरनुपहितो वर्तिता हे त्वमेव। उत्तमम् सत्त्वोन्मेषात् कदाचित् खलु विषयरसे दोषबोधेऽपि भूमन् सर्वोन्मेषात् कदाचित् खलु विषयरसे दोषबोधेऽपि भूमन् सर्वोन्मेषात् कदाचित् खलु विषयरसे दोषबोधेऽपि भूमन् भूयोऽप्येषु प्रवृत्तिः सतमसि रजसि प्रोद्धते दुर्निवारा भूयोऽप्येषु प्रवृत्तिः सतमसि रजसि प्रोद्धते दुर्निवारा भूयोऽप्येषु प्रवृत्तिः सतमसि रजसि प्रोद्धते दुर्निवारा
चित्तं तावद्गुणाश्च ग्रथितमिह मिथस्तानि सर्वाणि रोद्धुम् चित्तं तावद्गुणाश्च ग्रथितमिह मिथस्तानि सर्वाणि रोद्धुम् चित्तं तावद्गुणाश्च ग्रथितमिह मिथस्तानि सर्वाणि रोद्धुम् तुर्ये त्वय्येक भक्तिः शरणमिति भवान् हंसरूपीण्यगादीत् तुर्ये त्वय्येक भक्तिः शरणमिति भवान् हंसरूपीण्यगादीत् तुर्ये त्वय्येक भक्तिः शरणमिति भवान् हंसरूपीण्यगादीत्। उत्तमम्। सन्ति श्रेयांसि भूयांस्यपि रुचिभिदया कर्मिणां निर्मितानि श्रेयांसि भूयांस्यपि रुचिभिदया कर्मिणां निर्मितानि सन्ति श्रेयांसि भूयांस्यपि रुचिभिदया कर्मिणां निर्मितानि क्षुद्रानन्दाश्च शान्ता बहुविध गतयः कृष्णतेभ्यो भवेयुः कृष्णतेभ्यो भवेयुः क्षुद्रानन्दाश्च शान्ता बहुविधगतयः कृष्णतेभ्यो भवेयुः त्वञ्चाचख्याथ सख्ये ननु महिततमां श्रेयसां भक्तिमेकाम् त्वं चाचख्याथ सख्ये अनुमहिततमां श्रेयसां भक्तिमेकाम् त्वं चाचख्याथ सख्ये अनुमहिततमां श्रेयसां भक्तिमेकाम् त्वद्भक्त्यानन्दतुल्यः खलु विषयजुषां सम्मदः केन वा स्यात् त्वद्भक्त्यानन्दतुल्यः खलु विषयजुषां सम्मदः केन वा स्यात् त्वद्भक्त्यानन्दतुल्यः खलु विषयजुषां सम्मदः केन वा स्यात्। उत्तमम्। त्वद्भक्त्या तुष्टबुद्धेः सुखमिह चरतो विच्युताशस्य पाशाः त्वद्भक्त्या पुष्टबुद्धे सुखमिह चरतो विच्युताशस्य पाशाः त्वद्भक्त्या पुष्टबुद्धे सुखमिह चरतो विच्युताशस्य पाशाः सर्वास्युः सौख्यमय्यः सलिलकुहरगस्येव तोयैकमय्यः सर्वाभ्युत्तौख्यमय्यः सलिलकुहरगस्येव तोयैकमय्यः सर्वाभ्युः सौख्यमय्यः सलिलकुहरगस्येव तोयैकमय्यः सोऽयं खल्विन्द्रलोकं कमलज भवनं योगसिद्धीश्च हृद्याः सूर्यं फल्विन्द्रलोकं कमलजभवनं योगसिद्धीश्च हृद्याः सोऽयं फल्विन्द्रलोकं कमलजभवनं योगसिद्धीश्च हृद्याः नाकाङ्क्षत्येतदास्तां स्वयमनुपतिते मोक्षसख्येऽप्यनीहः नाकाङ्क्षत्येतदास्तां स्वयमनुपतिते मोक्षसौख्येऽप्यनीहः। उत्तमम्। त्वद्भक्तो बाध्यमानोऽपि च विषयरसैरिन्द्रिया शान्तिहेतोः त्वद्भक्तो बाध्यमानोऽपि च विषयरसैरिन्द्रिया शान्तिहेतोः त्वद्भक्तो बाध्यमानोऽपि च विषयरसैरिन्द्रिया शान्तिहेतोः भक्त्यैवाक्रम्यमाणैः पुनरपि खलु तैर्दुर्बलैर्नाभिजय्यः भक्त्यैवाक्रम्यमाणैः पुनरपि खलु तैर्दुर्बलैर्नाभिजय्यः भक्त्यैवाक्रम्यमाणैः पुनरपि खलु तैर्दुर्बलैर्नाभिजय्यः सप्तार्चिर्दीपितार्चिर्दहति किल यथा भूरिदारुप्रपञ्चम् सप्तार्चिर्दीपितार्चिर्दहति किल यथा भूरिदारुप्रपञ्चम् सप्तार्चिर्दीपितार्चिर्दहति किल यथा भूरिदारुप्रपञ्चम्
त्वद्भक्त्योधे तथैव प्रदहति दुरितं दुर्मदत्वेन्द्रियाणाम् त्वद्भक्त्योगे तथैव प्रदहति दुरितं दुर्मदत्वेन्द्रियाणाम् त्वद्भक्त्योगे तथैव प्रदहति दुरितं दुर्मदत्वेन्द्रियाणाम् उत्तमम् चित्तार्द्री भावमुच्चैर्वपुषि च पुलकं हर्षबाष्पं च हित्वा चित्राद्री भावमुच्चैर्वपुषि च पुलकं हर्षबाष्पं च हित्वा चित्राद्री भावमुच्चैर्वपुषि च पुलकं हर्षबाष्पं च हित्वा चित्तं शुद्ध्येत् कथं वा किमु बहु तपसा विद्यया वीतभक्तेः चित्तं शुद्धे कथं वा किमु बहु तपसा विद्यया वीतभक्तेः चित्तं शुद्धे कथं वा किमु बहु तपसा विद्यया वीतभक्तेः त्वद्गाथा स्वादसिद्धाञ्जनन सततमरी मृज्यमानो यमात्मा जनसततमरीमुच्यमानो यमात्मा त्वद्गाथा स्वादसिद्धां जनसततमरीमुच्यमानो यमात्मा चक्षुर्वत्तत्त्वसूक्ष्मं भजति न तु तथाभ्यस्तया तर्ककोट्या चक्षुर्वत्तत्त्वसूक्ष्मं भजति न तु तथा यस्तया तर्ककोट्या चक्षुर्वत्तत्त्वसूक्ष्मं भजति न तु तथा यस्तया तर्ककोट्या उत्तमम् ध्यानन्ते शीलयेयं समतनुसुखबद्धासनो नासिकाग्र ध्यानन्ते शीलयेयं समतनुसुखबद्धासनो नासिकाग्र ध्यानन्ते शीलयेयं समतनुसुखबद्धासनो नासिकाग्र न्यस्ताक्षः पूरकाद्यैर्जितपवनपथश्चित्तपद्मं त्ववाञ्चम् यस्ताक्षः पूरकाद्यैर्जितपवनपथश्चित्तपद्मं त्ववाञ्चम् यस्ताक्षः पूरकाद्यैर्जितपवनपथश्चित्तपद्मं त्ववाञ्चम् ऊर्ध्वाग्रं भावयित्वा रविविधुशिखिनः संविचिन्त्योपरिष्टात् ऊर्ध्वाग्रं भावयित्वा रविविधुशिखिनः संविचिन्त्योपरिष्टात् ऊर्ध्वाग्रं भावयित्वा रविविधुशिखिनः संविचिन्त्योपरिष्टात् तत्रस्थं भावये त्वां सजलजलधरः श्यामलं कोमलाङ्गम् तत्रस्थं भावये त्वां सजलजलधरश्यामलं कोमलाङ्गम् तत्रस्थं भावये त्वां सजलजलधरश्यामलं कोमलाङ्गम् उत्तमम् आनीलश्लक्ष्णकेशं ज्वलितमकरसत्कुण्डलं मन्दहास आनीलश्लक्ष्णकेशं ज्वलितमकरसत्कुण्डलं मन्दहास आनीलश्लक्ष्णकेशं ज्वलितमकरसत्कुण्डलं मन्दहास स्यन्दार्द्रं कौस्तुभश्रीपरिगतवनमालोरुहाराभिरामम् स्यन्दार्द्रं कौस्तुभश्री परिगतवनमालोरुहाराभिरामम् स्यन्दार्द्रं कौस्तुभश्री परिगतवनमालोरुहाराभिरामम् श्रीवत्साङ्कं सुबाहुं मृदुलसदुदरं काञ्चनच्छायचेलं श्रीवत्साङ्कं सुबाहुं मृदुलसदुदरं काञ्चनच्छायचेलम् श्रीवत्साङ्कं सुबाहुं मृदुलसदुदरं काञ्चनच्छायचेलम् चारुस्निग्धोरुमम्भोरुहललितपदं भावयेयं भवन्तम् स्निग्धोरुमम्भोरुहललितपदं भावयेयं भवन्तम् चारुस्निग्धोरुमम्भोरुहललितपदं भावयेयं भवन्तम् उत्तमम् सर्वाङ्गेष्वङ्गरङ्गत्
कुतुकमति मुहुर्धारयन्नीश चित्तम् सर्वाङ्गे कुतुकमतिमुहुर्धारयन्नीश चित्तम् सर्वाङ्गे कुतुकमतिमुहुर्धारयन्नीश चित्तम् तत्राप्येकत्र युञ्जे वदन सरसिजे सुन्दरे मन्दहासे तत्राप्येकत्र युञ्जे वदन सरसिजे सुन्दरे मन्दहासे तत्राप्येकत्र युञ्जे वदन सरसिजे सुन्दरे मन्दहासे तत्रालीनं तु चेतः परमसुखचिदद्वैतरूपे वितन्वन् तत्रालीनं तु चेतः परमसुखचिदद्वैतरूपे वितन्वन् तत्रालीनं तु चेतः परमसुखचिदद्वैतरूपे वितन्वन् अन्यन्नो चिन्तयेयं मुहुरिति समुपारूढयोगो भवेयम् अन्यन्नो चिन्तयेयं मुहुरिति समुपारूढयोगो भवेयम् अन्यन्नो चिन्तयेयं मुहुरिति समुपारूढयोगो भवेयम् उत्तमम् इत्थं त्वध्यानयोगे सति पुनरणिमाद्यष्टसंसिद्धयस्ताः इत्थं त्वध्यानयोगे सति पुनरणिमाद्यष्टसंसिद्धयस्ताः इत्थं त्वध्यानयोगे सति पुनरणिमाद्यष्टसंसिद्धयस्ताः दूरश्रुत्यादयोऽपि ह्यहमहमिकया सम्पतेयुर्मुरारे दूरश्रुत्यादयोऽपि ह्यहमहमिकया सम्पतेयुर्मुरारे दूरश्रुत्यादयोऽपि ह्यहमहमिकया सम्पतेयुर्मुरारे त्वत्सम्प्राप्तौ विलम्बावहमखिलमिदं नाद्रिये कामयेऽहम् त्वत्सम्प्राप्तौ विलम्बावहमखिलमिदं नाद्रिये कामयेऽहम् त्वत्सम्प्राप्तौ विलम्बावहमखिलमिदं नाद्रिये कामयेऽहम् स्वामेवानन्दपूर्णं श्लोक संख्या त्वामेवानन्दपूर्णं पवनपुरपते पाहि मां सर्वतापात् त्वमेवानन्दपूर्णं पवनपुरपते पाहि मां सर्वतापात् त्वामेवानन्दपूर्णं पवनपुरपते पाहि मां सर्वतापात् उत्तमम् इति भक्त्या विशुद्धचित्तस्यैव भगवत्स्वरूपध्यानयोग्यता वर्णनं पंचनवतितमं दशकं भक्तवत्सल भगवान की जय। भोजन विरामः। तद्विषय अनन्तरं అందుకోసం భోజనం చేసి కొంచెం బలం తీసుకొని మళ్ళీ కూర్చున్నాం. భోజనం కష్టం ఉంది. ఇంకొక దశ చదివేసి రేపు మిగతా భోజనం हेमन्तराणामकारः त्वं हि ब्रह्मैव साक्षात् त्वं हि ब्रह्मैव साक्षात् परगुरुमहिमन्नक्षराणाम् तारो मन्त्रेषु राज्ञां मनुरसि मुनिषु त्वं भृगुर्नारदोऽपि तारो मन्त्रेषु राज्ञां प्रतिपुरुषु त्वं भृगुर्नारदोऽपि तारो मन्त्रेषु राज्ञां मनुरसि मुनिषु
त्वं भृगुर्नारदोऽपि प्रह्लादो दानवानां पशुषु च सुरभिः पक्षिणां वैनतेयः पक्षिणां दैनतेयः प्रह्लादो दानवानां पक्षिणां दैनतेयः नागानामस्य नन्दः सुरसरिदपि च स्रोतसां विश्वमूर्ते उत्तमम् ब्रह्मण्यानां बलिस्त्वं क्रतुषु च जपयज्ञोऽसि वीरेषु पार्थः ब्रह्मण्यानां बलिस्त्वं प्रसिद्धयज्ञोऽसि वीरेषु पार्थः भक्तानामुद्धवस्त्वं बलमसि बलिनां धाम तेजस्विनां त्वम् कामतेजस्विनां त्वं भक्तानामुद्धवस्त्वं बलमसि बलिनां कामतेजस्विनां त्वम् नास्त्यन्तस्त्वद्विभूतेर्विकसदतिशयं वस्तु सर्वं त्वमेव नास्त्यन्तस्वद्विभूतेर्विकसदतिशयं वस्तु सर्वं त्वमेव नास्त्यन्तस्वद्विभूतेर्विकसदतिशयं वस्तु सर्वं त्वमेव त्वं जीवस्त्वं प्रधानं यदिह भवदृते तन्न किञ्चित् प्रपञ्चे त्वं जीवस्त्वं प्रधानं यदिह भवदृते तन्न किञ्चित् प्रपञ्चे त्वं जीवस्त्वं प्रधानं यदिह भवदृते तन्न किञ्चित् प्रपञ्चे उत्तमम् धर्मं वर्णाश्रमाणां श्रुतिपथविहितं त्वत्परत्वेन भक्त्या धर्मं वर्णाश्रमाणां शुद्धिपविहितं त्वत्परत्वेन भक्त्या धर्मं वर्णाश्रमाणां शुद्धिपविहितं त्वत्परत्वेन भक्त्या कुर्वन्तोऽन्तर्विरागे विकसति शनकैः सन्त्यजन्तो लभन्ते कुर्वन्तोऽन्तर्विरागे विकसतशनकैः सत्यजन्तो लभन्ते कुर्वन्तोऽन्तर्विरागे विकसतशनकैः सत्यजन्तो लभन्ते सत्ता स्फूर्तिप्रियत्वात्मकमखिलपदार्थेषु भिन्नेष्वभिन्नम् सत्ता स्फूर्तिप्रियत्वात्मकमखिलपदार्थेषु सत्ता स्फूर्तिप्रियत्वात्मकमखिलपदार्थेषु निर्मूलं विश्वमूलं परममहमिति त्वद्विबोधं विशुद्धम् निर्मूलं विश्वमूलं तद्विबोधं विशुद्धम् निर्मूलं विश्वमूलं परममहमिति तद्विबोधं विशुद्धम् उत्तमम् ज्ञानं कर्मापि भक्तिस्त्रितयमिह भवत् प्रापकं तत्र तावत् ज्ञानं कर्मापि ज्ञानं कर्मापि भक्तिस्थितयमिह भवत् प्रापकं तत्र तावत् निर्विण्णानामशेषे विषय इह भवेत् ज्ञानयोगेऽधिकारः निर्विण्णामशेषे निर्विण्णानामशेषे विषयः भवेत् ज्ञानयोगेऽधिकारः सक्तानां कर्मयोगस्त्वयि हि विनिहितो ये तु नात्यन्तसक्ताः सत्तायां कर्मयोगस्ति विनिहितो हेतुनान्यन्तसक्ताः सक्तानां कर्मयोगे विनिहितो हेतुनान्यन्तसक्ताः नाप्यत्यन्तं विरक्तास्त्वयि च
धृतरसा भक्तियोगो ह्यमीषाम् अत्यन्तं विरक्ता स्वैतरसा भक्तियोगो ह्यमीषा नाप्यत्यन्तं विरक्ता स्वैतरसा भक्तियोगो ह्यमीषा उत्तमम् ज्ञानं त्वद्भक्ततां वा लघु सुकृतवशान् मर्त्यलोके लभन्ते तस्मात् तत्रैव जन्म स्पृहयति भगवन्नाकगो नारको वा तत्रैव जन्म तस्मात् तत्रैव जन्म आपके प्रश्न का उत्तर चाहे स्वर्ग के हो चाहे नरक के हो इसी जन्म की इच्छा करते हैं आविष्टम मान्तु दैवात् भवजल निधि पोतायिते मर्त्य देहे आविष्टं मां तु दैवात् भवजलनिधि पोतायिते मर्त्य देहे आविष्टं मां तु दैवात् भवजलनिधि पोतायिते मर्त्य देहे त्वं कृत्वा कर्णधारं गुरुमनुगुणवातायितस्तारयेथाः उत्तमम् अव्यक्तं मार्गयन्तः श्रुतिभिरपि नयैः केवलज्ञानलुब्धाः अव्यक्तं श्रुतिभिरपि नयैः केवलज्ञानलुब्धाः व्यक्तं मार्गयन्तः श्रुतिभिरपि नयैः केवलज्ञानलुब्धाः क्लिश्यन्तेऽतीव सिद्धिं बहुतरजनुषामन्त एवाप्नुवन्ति क्लिश्यन्तेऽतीव सिद्धिं बहुतरजनुषामन्त एवाप्नुवन्ति क्लिश्यन्तेऽतीव सिद्धिं बहुतरजनुषामन्त एवाप्नुवन्ति दूरस्थः कर्मयोगोऽपि च परमफले नन्वयं भक्तियोगः दूरस्थः कर्मयोगोऽपि च परमफलेन वयं भक्तियोगः दूरस्थः कर्मयोगोऽपि च परमफलेन वयं भक्तियोगः त्वामूलादेव हृद्यस्त्वरितमयि भवत्प्रापको वर्धतां मे स्वरितमयि भवत्प्रापको वर्धतां मे मूलादेव हृद्यस्वरितमयि भवत्प्रापको वर्धतां मे उत्तमम् ज्ञानायैवाति यत्नं मुनिरपवदते ब्रह्मतत्त्वं तु शृण्वन् ज्ञानायैवाति यत्नं मुनिरपवदते ब्रह्मतत्त्वं तु शृण्वन् गाढं त्वत्पादभक्तिं शरणमयति यस्तस्य मुक्तिः कराग्रे किं शरणमयति यस्तस्य मुक्तिः कराग्रे भक्तिं शरणमयति यस्तस्य मुक्तिः कराग्रे त्वध्याने पीह तुल्या पुनरसुकरता चित्तचाञ्चल्यहेतोः त्वध्याने चाञ्चल्यहेतोः त्वध्याने तुल्या चाञ्चल्यहेतोः अभ्यासादाशु शक्यं तदपि वशयितुं त्वत्कृपाचारुताभ्याम् अभ्यासादाशु शक्यं तदपि वशयितुं अभ्यासादाशु शक्यं तदपि वशयितुं उत्तमम् निर्विण्णः कर्म मार्गे
खलु विषमतमे त्वत्कथादौ च गाढम् निर्विण्णः कर्म मार्गे खलु विषमतमे तत्कथादौ च गाढम् निर्विण्णः कर्म मार्गे खलु विषमतमे त्वत्कथादौ च गाढम् जातः श्रद्धोऽपि कामानयि भुवनपते नैव शक्नोमि हातुम् जातः श्रद्धोऽपि कामानयि भुवनपते नैव शक्नोमि हातुम् जातः श्रद्धोऽपि कामानयि भुवनपते नैव शक्नोमि हातुम् तद्भूयो निश्चयेन त्वयि निहितमना दोषबुद्ध्या भजंस्तान् तद्भूयो निश्चयेन बुद्ध्या वचंसा तद्भूयो निश्चयेन त्वयि निहितमना दोषबुद्ध्या वचंसा पुष्णीयां भक्तिमेव त्वयि हृदयगते मङ्क्षु नङ्क्ष्यन्ति संगाः पुष्णीयां भक्तिरेव त्वयि हृदयगते नक्ष्यन्ति संगाः पुष्णीयां भक्तिमेव त्वयि हृदयगते नक्ष्यन्ति संगाः उत्तमम् कश्चित् क्लेशार्जितार्थक्षय विमलमतिर्नुद्यमानो जनौघैः कश्चित् क्लेशार्जिता यमानो जनौघैः कश्चित् क्लेशार्जितार्थक्षयविमलमतिर्मुद्यमानो जनौघैः प्रागेवं प्राह विप्रो न खलु मम जनः कालकर्मग्रहा एवं प्राप्तितो धर्मगणः ग्रहावा एवं प्राह विप्रो न खलु मम जनः कालकर्मग्रहावा चेतो मे दुःख हेतुस्तदिह गुणगणं भावयत् सर्वकारीति चेतो मे दुःखहेतुस्तदिह गुणगणं भावयत् सर्वकारीति चेतो मे दुःखहेतुस्तदिह गुणगणं भावयत् सर्वकारीति कारीति उक्त्वा शान्तो गतस्त्वां मम च कुरु विभो तादृशीं चित्तशान्तिम् उक्त्वा शान्तो विभो तादृशीं चित्तशान्तिम् उक्त्वा शान्तो गतस्त्वां मम च कुरु विभो तादृशीं चित्तशान्तिम् उत्तमम् ऐलः प्रागुर्वशीं प्रत्यतिविवशमनाः सेवमानश्चिरन्ताम् अनिलः प्रागुर्वशीं प्रत्यज विवशमनास्तेव स्थिरन्ता ऐलः प्रागुर्वशीं प्रत्यविवशमनास्थिरन्ता गुर्वशीं प्रत्यतिविवशमनास्तेव मानस्थिरन्ताम् गाढं निर्विद्य भूयो युवति सुखमिदं क्षुद्रमेवेति गायन् निर्विद्य भूयो युवति सुखमिदं क्षुद्रमेवेति गायन् गाढं निर्विद्य भूयो युवति सुखमिदं क्षुद्रमेवेति गायन् त्वद्भक्तिं प्राप्य पूर्णः सुखतरमचरत् तद्वदुद्धूय सङ्गम् भक्तिं प्राप्य पूर्णः सुखतरं तद्वदुद्धूतसङ्गम् भक्तिं प्राप्य पूर्णः सुखतरं तद्वदुद्धूतसङ्गम् भक्तोत्तंसं क्रियामां पवनपुरपते हन्त मे रुन्धिरोगान् भक्तोत्तम संक्रिया मां पवनपुरपते हन्त मे रुन्धिरोगान् उत्तमम् इति भगवद्विभूतिवर्णनं कर्मज्ञानभक्तिमार्गाधिकारिवर्णनं चित्तोपशमप्रार्थनावर्णनं च षण्णवतितमं दशकं पवनपुरपति श्रीकृष्ण की जय। त्रैगुण्याद् भिन्नरूपं
भवति हि भुवने हीनमध्योत्तमं यत् त्रैगुण्यात् भिन्नरूपं भवति भुवने हीनमध्योत्तमं यत् त्रैगुण्यात् भिन्नरूपं भवति भुवने हीनमध्योत्तमं यत् 5 मिनट अधिक नहीं। ज्ञानौ श्रद्धा च कर्ता वसतिरपि सुखं कर्म चाहार भेदाः ज्ञानं श्रद्धा च कर्ता वसतिरपि सुखं कर्म चाहारेण ज्ञानं श्रद्धा च कर्ता वसतिरपि सुखं कर्म चाहारेण त्वत्क्षेत्रत्वन्निषेवादितु यदिह पुनस्त्वत्परं तत्तु सर्वम् क्षेत्रनिषेवा तत्तु सर्वं क्षेत्रनिषेवा परं तत्तु सर्वं त्वत्क्षेत्रत्वन्निषेवादि तु यदिह पुनस्त्वत्परं तत्तु सर्वम् प्राहुर्नैर्गुण्यनिष्ठं तदनुभजनतो मंक्षु सिद्धो भवेयम् प्राहुर्नैर्गुण्यनिष्ठं तदनुभजनतो मंक्षु सिद्धो भवेयम् प्राहुर्नैर्गुण्यनिष्ठं तदनुभजनतो मंक्षु सिद्धो भवेयम् उत्तमम्। त्वय्येवन्यस्तचित्तः सुखमयि विचरन् सर्वचेष्टास्त्वदर्थम् त्वद्भक्तैः सेव्यमानानपि चरितचरानाश्रयन् पुण्यदेशान् भक्तैः सेव्यमानानपि चरितचरानाश्रयन् पुण्यदेशान् दस्यौ विप्रे मृगादिष्वपि च सममतिर्मुच्यमाना वमाना दस्यौ विप्रे मृगादिष्वपि च सममतिर्मुच्यमाना वमाना दस्यौ विप्रे मृगादिष्वपि च सममतिर्मुच्यमाना वमाना स्पर्धासूयादिदोषः सततमखिल भूतेषु सम्पूजये त्वाम् उत्तमम्। त्वद्भावो यावदेषु स्फुरति न विशदं तावदेवं ह्युपास्तिम् मद्भावो यावदेषु स्फुरति न विशदं तावदेवं ह्युपास्तिम् कुर्वन्नैकात्म्यबोधे झटिति विकसति त्वन्मयोऽहं चरेयम् कुर्वन्नैकात्म्यबोधे झटिति विकसति त्वन्मयोऽहं चरेयम् कुर्वन्नैकात्म्यबोधे झटिति विकसति त्वन्मयोऽहं चरेयम् त्वद्धर्मस्यास्य तावत् किमपि न भगवन् प्रस्तुतस्य प्रणाशः धर्मस्यास्य तावत् किमपि न भगवन् प्रस्तुतस्य प्रणाशः धर्मस्यास्य तावत् किमपि न भगवन् प्रस्तुतस्य प्रणाशः तस्मात् सर्वात्मनैव प्रदिश मम विभो भक्तिमार्गं मनोज्ञम् तस्मात् सर्वात्मनैव दिश मम विभो भक्तिमार्गं मनोज्ञम् तस्मात् सर्वात्मनैव प्रदिश मम विभो भक्तिमार्गं मनोज्ञम् उत्तमम्। तं चैनं भक्तियोगं दृढयितुमयि मे साध्यमारोग्यमायुः तं चैनं भक्तियोगं दृढयितुमयि मे साध्यमारोग्यमायुः तं चैनं भक्तियोगं दृढयितुमयि मे साध्यमारोग्यमायुः तिष्ठ्या तत्रापि सेव्यं
तव चरणमहो भेषजायेव दुग्धम् शिष्यापत्रापि सेव्यम् अहो भेषजायेव दुग्धम् शिष्यापत्रापि सेव्यम् तव चरणमहो भेषजायेव दुग्धम् मार्कण्डेयो हि पूर्वम् गणकनिगदितद्वादशाब्दायुरुच्चैः देवो हि पूर्वम् मार्कण्डेयो हि पूर्वम् गणकनिगदितद्वादशाब्दायुरुच्चैः सेवित्वा वत्सरं त्वाम् तव भटनिवहैर्द्रावयामास मृत्युम् सेवित्वा वत्सरं सेवित्वा वत्सरं त्वां तव भटैर्द्रावयामास मृत्युम् ఓం తత్సత్. ఇది నారాయణీయ స్తోత్రే ఏకాదశ స్కంధ పరిచ్ఛేద సమాప్త. కాయేన వాచా మనసేంద్రియైర్వా కరోమి యద్యత్ సకలం పరస్మై నారాయణాయేతి సమర్పయామి. శ్రీకృష్ణార్పణమస్తు. భక్తవత్సల భగవాన్ కీ జయ.